नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिका इस्राയേൽ राष्ट्राभ्यां संयुक्ते कृते सैनिकनिर्णये इरान् राष्ट्रस्य परमोन्नत नेता श्री अयतुल्ला अली खमेनेई हतः इति इरान् राष्ट्रेण स्थिरीकृतम् अस्ति। अमेरिका इस्राയേൽ राष्ट्रे दिनात् पूर्वमेव अस्य हत्यासम्बन्धिनी वार्ता आनीतवन्त आस्ताम्। आक्रमणे अस्य पुत्री भागिनेयः पौत्री च हताः आसन्। तस्नीं फार् प्रभृतीनि इरान् वार्तामाध्यमस्थापनानि वार्तामिमां स्थिरीकृतां च आसीत्। अस्य मरणात् परम् इरान् राष्ट्रे 40 दिनानि औद्योगिकानि दुःखाचरणानि 7 दिनविराम अवधिश्च सर्वकारेण प्रख्यापिता। अमेरिका इस्राയേൽ राष्ट्रे संयुक्ते कृते आक्रमणे रात्रौ सर्वत्र व्योमाक्रमणाः अजायन्त। 200 जनाः 1000 परं जनाः मारिताश्च। इरान् राष्ट्र प्रतिरोधमन्त्री असीस् नसीर् सादा, विप्लवसेना अध्यक्षः श्री मुहम्मद पाक्पोर, प्रतिरोध उपदेष्टा अली शम्खानी अभिभाव्य वरिष्ठाः सैनिकमेधाविनाः हताः सन्ति। परिसरमलिनीकरणात् मुक्तिं लब्धुं रेल्यानानां डीസൽ യാന്ത്രിക മെഷീൻ ഉപേക്ഷ്य वैद्युतचालक एञ्जिन् മേഖലാസു परिवर्तयितुं केन्द्र रेल् संघः निश्चिताय। यात्रार्थं वस्तूनां यात्रिकाणां च कृते चलन्तः 500 डीസൽ एञ्जिन् यात्रासेवनादि निरोद्धुमेव पद्धतिः। भारतराष्ट्रे 17,100 किलोमीटर् मार्गेषु केवलं 5,400 किलोमीटर् मार्गे एव अवशिष्टे समये रेल् संघः ईदृश नूतन निर्णयः करिष्यति। दीर्घदूर वस्तुगमनागम विषये संपूर्णतया डीസൽ യാന്ത്രിക एञ्जिन् एव समाश्रयति। अधुना दीर्घदूर रेल् यात्रा सेवनानि केबल् द्वारा वैद्युतिम् उपयुज्यमानानि रेल् यानानि एव चलन्ति। धन्यवादः।